श्रेयो हि ज्ञानमभ्यासात् ज्ञानध्यानं विशेष्यते ध्यानोत्करणफलत्यागास्त्यागशान्तिरनन्तरम् अज्येष्ठासुभूतानां मैत्रः करुणा एव च निम्रमो निरहङ्कारः समादुःखसुखाख्यमी सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः भर्ज्यावृतो मनर्बुद्धि भक्तः समे प्रियः यस्मान् द्विजते लोकलोका न द्विजते ददः हर्षामर्षभेदव्रेगैः भुक्तो च सतमे प्रियः अनपेक्षा सुचिर्दाख्या उदासीनो गतव्यथः सर्वारम्भ परित्यागी जुमा भक्तः समे प्रियः जो न हुष्यति न ध्याष्टि न शोचति न काङ्क्षति शुभाशुभ परित्यागी भक्तिमान् च समे प्रियः समः शत्रौ च मित्रे च तथा मानापमानयोः शीतोष्णो सुखदुःखेषु समसङ्गविवर्जितः तुल्यानिदस्तुते मुनि सन्तुष्टो येन केनचित् अनिकेतः स्थिरमूर्ति भक्तिमान् मे प्रियो नरः।